नमो नमः। भवतां सर्वेषामपि हार्दं हार्दं सुस्वागतमस्ति अद्यतन सद्यस्क कक्षायाम्। अद्य सम्भाषणस्य चतुर्थः दिवसः अस्ति। यावत् वयं पठितवन्तः ततः वयम् अग्रे चलामः। तर्हि सरस्वती वन्दनां करिष्यति अमित जोशी महोदय, करोतु। सरस्वती वन्दनाम् अथवा गणेश वन्दनां किमपि करोतु महोदय। ध्वनिः गच्छति? आं महोदय आगच्छति। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावर कर या वीणावर कर दण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिर्भि देवे सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजायापः। निःशेषजाड्यापः। अस्तु। ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गत दिवसे किं किं पठितवन्तः? कस्यापि स्मरणे अस्ति? कोऽपि स्मरणं कृतवान् अस्ति? एकवचन बहुवचन समय श्वः परश्वः अद्य ह्यः प्रश्नकोश प्रश्नकोशः। अस्तु, वयं बहुवचनं पठितवन्तः। एकवचनस्य बहुवचनं कथं परिवर्तनं करणीयं, तदनन्तरं वयं पठितवन्तः भवान् भवन्तौ भवन्तः भवान् भवन्तः। तदनन्तरं तथैव स्त्रीलिङ्गे भवती भवत्यः भवती भवत्यः भवती जननी भवत्यः जनन्यः, एवं प्रकारेण। तदनन्तरं पुनः अहं वयम्, अहं भारतीयः वयं भारतीयाः, अहं भक्ता वयं भक्ताः, अहं सैनिकः वयं सैनिकाः। पुनश्च कति इति आधारीकृत्य कति गृहाणि सन्ति, कति भवनानि सन्ति, एतत् सर्वं वयं पठितवन्तः। पुनश्च स्यूतः, सप्तमी विभक्तिं वयं पठितवन्तः न? सप्तमी विभक्ति में कैसे परिवर्तन होता है, उन सबको पढ़ने के पश्चात वयम् अभ्यासं किञ्चित् कृतवन्तः। कथं सप्तमी विभक्तौ परिवर्तनं भवति, कस्मिन् लिङ्गे एतावत् सर्वमपि वयं मन्ये एतावत् पठितवन्तः। इतः एव किञ्चित् अद्य स्वः परश्वः प्रापरश्वः अद्य ह्यः पर्ह्यः प्रापरे एतावत् जातमासीत् सम्यक्तया। गणेशस्य दिनचर्या इतः आरम्भः करणीयः आसीत्। गणेशस्य दिनचर्या यथा आसीत् तथा भवन्तः एकम् एकं वाक्यानि वदन्तु। तर्हि धनराज सोलंकी महोदय, एकं वाक्यम्। अहं प्रातः 6:00 जागरणं करोमि। आम्। अर्चना महोदय। सार्धषड्वादने दन्तधावनं करोमि। 6:30 दन्तधावनं करोति, शोभनम्। अमित जोशी महोदय।
एकादशवादने समाचारपत्रं पठामि। शोभनम्। अभिषेक वाजपेयी महोदय, भवतः ध्वनिः न आगच्छति, मन्ये अन्तर्जालसमस्या स्यात्। अस्तु, अन्यं वदामि। दीप शाह महोदय, दीप शाह महोदय। अहं सप्तवादने योगासनं करोमि। सप्तवादने योगासनं करोति। अस्तु। दीपांशी त्यागी महोदय। महोदय, अहम् 8 वादने अल्पाहारं करोमि। अस्तु। धनराज सोलंकी महोदय अभवत्। धापू चौधरी। अहं 9:30 विश्वविद्यालयं गच्छामि। ज्योत्सना श्रीनिवासन महोदय। अहम् 8 वादने संस्कृतपाठं शृणोमि। अस्तु, शोभनं। पूजा सियोल महोदय। अहं रात्रौ 8 वादने द्वितीयस्तरीयकक्षां करोमि। रंजना सिंह महोदय। प्रातः 7 वादने उत्तिष्ठति। अस्तु। सुरेखा महोदय। अहं प्रातःकाले 5:05 ध्यानं करोमि। अस्तु। प्रातःकाले 5:05 ध्यानं करोति। शोभनम्। मन्ये एतावत्पर्यन्तं जातं न? सर्वेपि अवगतवन्तः। इदानीम् अग्रे संख्या। संख्या कस्य कस्य स्मरणे अस्ति भवन्तः एव वदन्तु न। 1तः 100 पर्यन्तम् अस्ति, तर्हि अस्मिन् कः 50 संख्यां पर्यन्तं श्रावयितुं शक्नोति? मम पार्श्वे इतोपि एकं PDF अस्ति, अहं प्रेषयिष्यामि अद्य अथवा श्वः। तस्मिन् संशोधितरूपेण एकस्य वर्णस्य कति नाम प्रकारकाः भवन्ति इत्युक्ते यदि तस्य प्रकारद्वयम् अस्ति तत् सर्वमपि तस्मिन् अहं लिखितवान् अस्मि। तर्हि अत्र वक्तुं वदिष्यति अमित जोशी महोदय। आरम्भं करोतु। 1 2 3 4 एवं प्रकारेण। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 19 20 23 24 25 26 27 28 29 30 29 32 33 29 चतुर् कथं पठति भवान्? 29 32 29 भवति किं? 29 29 31 31 हाँ तो 31 31 32 33 चतुर्त्रिंशत् 35 षट्त्रिंशत् 37 38 39
नवत्रिंशत् चत्वारिंशत्। चत्वारिंशत्। अस्तु अस्तु भवतु अग्रे इदानीं वदिष्यति आस्था शुक्ला महोदय। चत्वारिंशत् आरभ्य एकतः आरभ्य। एकतः अस्तु। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत्। इतोपि वा? एतावदेव। अन्यः कः वक्तुमिच्छति? महोदय इतोपि वा पर्याप्तम्? पर्याप्तं पर्याप्तं। म्यूट् आसम्। एतावदेव। अन्यः सुरेखा महोदय भवती वक्तुमिच्छति वा? वक्तुं शक्नोति? आम् महोदय। एकतः आरम्भं करोतु। अत्र अहं नाम किञ्चित् अहम् एकवारं वदन्तु अनन्तरं बोधयिष्यामि। चलतु आरम्भं करोतु। एकः द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः। अग्रे नहीं आता महोदय। अस्तु। विंशतितः अग्रे न आगच्छति? अन्यः कः वक्तुमिच्छति? विंशतितः अग्रे कः वदिष्यति? पूजा सियोल। तदनन्तरं पूजा सियोल वदतु अग्रे। प्रारम्भ करोमि। विंशतिपर्यन्तम् अभवत्। विंशतितः अग्रे चलतु भवती। एकविंशति द्वाविंशति एक निमेष। हरि ओम्। चतुर्विंशति। एक तिष्ठतु तिष्ठतु। विंशति नास्ति, अत्र अस्ति विंशतिः। एकविंशतिः। अस्तु महोदय। विंशतिः एकविंशतिः द्वाविंशतिः त्रयोविंशतिः। हरि ओम् हरि ओम्। अत्र तीः इति एतावत् तीः इत्युक्ते भवती वदति ईकारान्त। अत्र अस्ति ईकारान्त। दीर्घ ईकारान्त नास्ति। बड़ी ई की मात्रा नहीं है। विंशतिः विंशतिः। यथा कविः मुनिः ऋषिः तथैव विंशतिः एकविंशतिः द्वाविंशतिः। वदतु अग्रे। त्रयोविंशतिः चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः सप्तविंशतिः अष्टाविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् द्वात्रिंशत् त्रिस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् नवत्रिंशत्
चत्वारिंशत् एकचत्वारिंशत् द्वाचत्वारिंशत् त्रिश्चत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षड्चत्वारिंशत् सप्तचत्वारिंशत् अष्टाचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् हाँ, शोभनम् एकपञ्च पर्याप्तम् एतत् PDF दृश्यते, सर्वे द्रष्टुं शक्नुवन्ति? आं महोदय। आम् अस्तु, तर्हि एतस्यानुसारम् अहं किञ्चित् बोधयामि, यत् पश्यन्तु इदानीं। तर्हि अत्र दृश्यते, पश्यन्तु, अत्र अहं चतुर्पर्यन्तं किञ्चित् पूर्णरूपेण रक्तवर्णीयं नास्ति, किन्तु रक्तवर्णीयमेव चिन्तयन्तु न। एवम् अहं चतुर्पर्यन्तं कृतवान् अस्मि। इत्युक्ते चतुर्पर्यन्तं त्रिषु लिंगेषु भवति। तीनों लिंगों में 1 से लेकर के 4 तक होते। यथा एकः बालकः, एका छात्रा, एकं फलम्। त्रिषु लिंगेषु भवत् वाक्यम्। अग्रे द्वौ पुरुषौ, द्वे महिले, द्वे फले, त्रयः शिक्षकाः, तिस्रः शिक्षिकाः, त्रीणि व्यजनानि। ज्ञातवन्तः सर्वेपि? अग्रे अस्ति चत्वारः गोलदीपाः, चत्वारः गोलदीपाः, चतस्रः दूरवाण्यः, चतस्रः दूरवाण्यः, चत्वारि शाकानि, चत्वारि शाकानि। नाम एकतः चतुर्पर्यन्तं संख्याभेदः भवति, त्रिषु लिंगेषु भवति परिवर्तनं। तदनन्तरं पञ्चतः आरभ्य 9-10 पर्यन्तं भवति एकस्मिन्नेव लिङ्गे, इत्युक्ते तथैव सर्वस्मिन् लिङ्गे तथा एव प्रयोगः भवति। नपुंसकलिङ्गे इति चिन्तयन्तु। 5तः आरभ्य किन्तु यदि 9-10 अहम् एतदर्थं वदामि, यदि अत्र 9-10 स्थाने 29 अथवा 29 अस्ति, तर्हि इतः आरभ्य स्त्रीलिंगं भविष्यति। 20 से कहने का तात्पर्य है कि 20 ये हो जाता है स्त्रीलिंग में, 29 भवति, 29 स्त्रीलिंगे, 9-10 इति अस्ति नपुंसकलिंगे। पुनः यदि 29 अथवा 29 अस्ति, तर्हि 19 तः 29 तः 99 पर्यन्तं 99 न पर्यन्तं स्त्रीलिंगे भवति, संख्या स्त्रीलिंगे भवति। 19 से लेकर के 99 तक स्त्रीलिंग में होती है संख्या। तदनंतरम एक निमेष, तदनंतरम शतम, शतम इति अस्ति नपुंसकलिंगे, अतः शतं तः अग्रे प्रायशः नपुंसकलिंगे भवति। शतं, सहस्रं, 10,000, अयुतं, नियुतं, केवलं यथा कोटिः अस्ति तर्हि कोटिः इति स्त्रीलिंगे, अन्यथा तथानुगुणं पुल्लिंगे अपि अस्ति, मध्ये मध्ये प्रायशः तु नपुंसकलिंगे। वयं कथं कुत्र कुत्र परिवर्तनं भवति तत्र पश्यामः। तर्हि 1तः 4 पर्यन्तं वयं ज्ञातवन्तः। अत्र षट् स्थाने षट् अपि भवति, षड् अपि भवति न विकल्पेन, इत्युक्ते द्वयमपि शुद्धम् अस्ति। तदनन्तरम् 8 अष्टौ द्वयमपि शुद्धम्।
अत्र द्वितीयं द्वादश यथा अत्र अस्ति द्वादश, तर्हि द्वादश इति अस्ति चत्वारिंशत्तः अग्रे 40 के बाद। अत्र द्वि अपि भवति विकल्पेन, द्वा अपि, द्वा तु अस्ति एव, द्वाचत्वारिंशत् अथवा द्विचत्वारिंशत् विकल्पेन। तथैव अत्र त्रिस्थाने अपि भवति, मूलरूपेण 2 और 8। अष्टादश अस्ति सर्वत्र चत्वारिंशत्तः पूर्वम् इत्युक्ते अष्टादश, अष्टाविंशतिः, अष्टात्रिंशत्। चत्वारिंशत्तः उपरि तत्र विकल्पेन अष्टाचत्वारिंशत् अपि भवति, अष्टचत्वारिंशत् अपि भवति। 40 के ऊपर आप अष्टचत्वारिंशत् भी कर सकते हैं या फिर अष्टाचत्वारिंशत्, अष्टपंचाशत्, अष्टापंचाशत्, अष्टषष्टिः, अष्टाषष्टिः, अष्टसप्ततिः, अष्टासप्ततिः। तदनन्तरं तथैव अग्रे भवति। एकवारम् अहं 100 पर्यन्तं दर्शयिष्यामि। तर्हि एकवारं वयम् उच्चारणं कुर्मः। 11 वदन्तु। कुत्र कुत्र परिवर्तनं भवति एवमेव ज्ञानमपि भवति भविष्यति। 11, 12, द्वादश, 13, त्रयोदश, 14, चतुर्दश, मिलित्वा वदन्तु, कोऽपि अन्ते न वदेत्। जिनको बाद में बोलना हो म्यूट म्यूट कृपया कुर्वन्तु न। 15, पंचदश, 16, षोडश, 17, सप्तदश, सप्तदश, 18। अष्टादश, अधुना अत्र पश्यामः चेत् 19, तदनन्तरम् 29 तथा च 29। अत्र संख्यात्रयम् अस्ति न। 19 सामान्यमेव, तदनन्तरं यदा आवश्यकता न भवति तदा म्यूट् भवन्तु सर्वेपि। 19 सामान्यरूपेण, तदनन्तरं भवति 29। ऊन इत्युक्ते न्यूनं। कियत् न्यूनम् अस्ति इति तत्र नास्ति। अतः यदि किमपि न उच्यते तदा एकमिति वयं जानीमः। यथा 29, एक ऊन, एकं न्यूनमस्ति कस्मिन् 20 मध्ये, अतः 29 एवं भवति। 29 यदि अस्ति तथापि वयम् एकम् एव तत्र मन्यामहे यत् एकमेव अस्ति। 29 अथवा 29 समानमेव, 9, 10, 29, 29। तथैव अग्रे यथा अहम् उक्तवान्, अत्र केवलं यत्र यत्र मूलरूपेण परिवर्तनम्, अत्रापि 29, 29, 29। अग्रे पुनः कुत्र कुत्र 40 पर्यन्तं वयं पश्यामः। यथा अत्र पश्यन्तु, 42 अपि भवति, 240 अपि भवति। 43 इत्युक्ते 43, 340 विकल्पेन। इतोपि सर्वं समानमेव। पुनः 48, 48, अत्र आकारान्तः मन्ये विस्मृतवान् अस्मि, अतः 48, 48 द्वयमपि विकल्पेन। तथैव 49, 49, 49 न। 52, 250, 53, 350, 54, 450। यावतानि इत्युक्ते यावत् परिवर्तनं भवितुं शक्नोति अस्मिन् मध्ये अहं स्थापितवान् अस्मि। अहं भवद्भ्यः सर्वेभ्यः अपि प्रेषयिष्यामि। अब इदानीम् अग्रे वयं चलामः। तर्हि तद् दर्शयामि यत् वयं पठन्तः स्मः। अग्रे अस्ति समयः।
पंचवादनम कः समयः? पंचवादनम हम्म। षड्वादनम कः समयः? षट्वादनम षड्वादनम् अत्र सन्धिः भवति चेत् षट् न भवति षड् एव भवति न। षड्वादनम् कः समयः? सप्तवादनम सप्तवादनम् कः समयः? अष्टवादनम अष्टवादनम् कः समयः? नववादनम नववादनं शोभनम्। सम्प्रति कः समयः? दशवादनम दशवादनं न, एकादशवादनं। नराज महोदय म्यूट् भवतु, भवतः गृहात् बहु ध्वनिः आगच्छति, कोलाहलः। यत्र पठन्तु यत्र शान्तिः भवेत् तत्र उपविश्य पठन्तु, अन्यथा पठिष्यन्ते किन्तु एकस्मिन् करणे गमिष्यति तथा च द्वितीयः यः करणः अस्ति तस्मात् निर्गमिष्यति यत्किमपि पठिष्यन्ति। अतः एतदर्थं शान्तियुक्तं वातावरणं भवेत् यत्र तथैव पठन्तु उपविश्य। सपाद पंचवादनम कः समयः? सपाद सार्ध अत्र पश्यामः चेत् सार्धचतुर्वादनं कः समयः? अत्र कः समयः? सार्धपञ्चवादनम सार्धपञ्चवादनं शोभनम्। पादोन अष्टवादनं कः समयः? पादोन अष्टवादनं कः समयः? पादोन षट्वादनम पादोन षड्वादनं शोभनम्। हाँ तर्हि एवम् एकः एकः वदेत्। अर्चना महोदय वदतु एकं। षड्वादनम् अग्रे सपादषड्वादनम् सार्धषड्वादनम् एकोनसप्तवादनम् नहीं पादोनसप्तवादनम् पादोन सप्तवादनं शोभनम्। अग्रे वदिष्यति पूजा महोदय, एवम् आधारीकृत्य वदतु। सप्तवादनम् सपादसप्तवादनम् सार्धसप्तवादनम् पादोन अष्टवादनम्। नीरजा महोदय। जी सर। अष्टवादनम् सपाद अष्टवादनम् सार्ध अष्टवादनम् पादोन नववादनम्। जी सर। ज्योत्स्ना महोदय। नववादनं सपाद नववादनं सार्ध नववादनं पादोन दशवादनम्। अस्तु। सुरेखा महोदय। दशवादनं सपाददशवादनं सार्धदशवादनं पादोन एकादशवादनम्। पादोन एकादशवादनं शोभनम्। अत्र चिन्तयन्तु, अत्र लिखितमस्ति द्वादश। दीप महोदय वदतु। द्वादशवादनं सपाद द्वादशवादनं सार्ध द्वादशवादनं पादोन एकवादनं। पादोन एकवादनं शोभनम्। रंजना महोदय। रंजना महोदय।
आं महोदय। भवती चिन्तयतु, तत्र लिखितमस्ति चतुर्वादनम्। चतुर्वादनं सपादचतुर्वादनं सार्धचतुर्वादनं पादोनपञ्चवादनं। पादोनपञ्चवादनं, शोभनम्, उत्तमम्। इत्युक्ते भवन्तः जानन्ति, ज्ञातवन्तः न? अग्रे वयं पश्यामः। अत्र अहं पुनः दर्शयामि। महोदय महोदय, हाँ, ये चतुर्वादनम कैसे हो गया? अभी संख्या में हमने चत्वारः, चतस्रः और चत्वारि पढ़ा जी। तो यहाँ चतुर्वादनम कैसे? चत्वारः वादनम या चत्वारि वादनम, चतस्रः वादनम, ऐसा क्यों? किमस्ति तत्र वयं पठितवन्तः पूर्वं किं लिङ्गानुसारं न? यदा यहाँ तो वादनम में समयः नपुंसकलिंग है। नपुंसकलिंगे, ठीक। तो चत्वारि वादनम क्यों नहीं हुआ? नपुंसकलिंग में वहाँ चत्वारि फलानि ऐसा बताए, तो यहाँ पर चत्वारि वादनम क्यों नहीं? मूल रूपेण किं भवति? यथा पश्यन्तु, यदा अग्रे पठन्ति, संख्याम् अग्रे पठन्ति, अहं दर्शयामि किञ्चित् द्वितीयं PDF न यत् दर्शयन् आसम्, तत् पश्यन्तु भवन्तः। संख्या अत्र पश्यन्तु। अब यथा पश्यन्तु, द्वाद्वि इति विकल्पेन भवति न? तदनन्तरं भवति त्रयः अथवा त्रि। अन्ते पश्यामः चेत् सर्वं व्याकरणस्य नियमः अस्ति, तस्मात् अस्मिन् अग्रे किञ्चित् परिवर्तनं भवति। अनन्तरं चत्वारिंशत्तः अग्रे सर्वमपि सम्यक् अस्ति। अत्र पश्यन्तु, यथा द्वाषष्टिः द्विषष्टिः, तथानुगुणं तर्हि यथा एकवादनं द्विवादनं, समस्या तु नास्ति न? मूलरूपेण यत् अग्रे तदेव प्रसिद्धिरूपेण। अब यथा सर्वत्र द्वादश, द्वाविंशतिः इति सर्वमपि सर्वत्र भवति चत्वारिंशत्तः पूर्वं। द्विषष्टिः एतदर्थम् अथवा द्विपञ्चाशत् द्विचत्वारिंशत् एतदर्थं प्रसिद्धरूपेण अस्ति। अत्र तु अहं द्वयमपि लिखितवान् अस्मि, किन्तु मूलरूपेण बहवः द्वि इति यद्विकल्पस्य अस्ति तदेव लिखन्ति। यतोहि अत्र प्रमुखरूपेण परिवर्तनं किञ्चित् अस्ति, यतः तदेव स एव नाम प्रसिद्धिः अस्ति तदेव न? तर्हि अग्रे पश्यामः चेत् त्रिवादनं कथं? यथा त्रयः षष्टिः, तदनन्तरम् अत्र किमस्ति? त्रिषष्टिः न? तर्हि तथानुगुणं त्रिवादनं। चतुः चतुर्वादनं, चतुः इत्यस्य चतुः विसर्गः भवति। तदनन्तरं अत्र मन्ये अहं ध्यानं न दत्तवान् अस्मि, एतदर्थम् अत्र एकस्मिन् स्थाने विसर्गः भविष्यति, चतुः षष्टिः। तो एकस्मिन् स्थाने तु भवति चतुष्षष्टिः, एकस्मिन् स्थाने चतुष्षष्टिः, एकस्मिन् चतुः षष्टिः। अतः तथानुगुणं चतुः वादनं सन्धिः भवति चतुर्वादनम्। अग्रे तु समस्या मन्ये नास्ति। चतुः पञ्च षट् सप्त अष्ट नव दश, एतदस्ति व्याकरणस्य नियमानुसारं तथा भवति। विकल्पः तथा अस्ति, एतदर्थं तत्र तथानुगुणं भवति। त्रयः वादनम और त्रिवादनम दोनों बोला जा सकता है ना? त्रयः एतदर्थं न वक्तुं शक्यते यत् त्रयः इति पुल्लिङ्गे अस्ति। त्रयः इति पुल्लिङ्गे अस्ति। एकं तत्र द्वि त्रि इति
चतुः नाम सर्वस्मिन् लिङ्गे भवति न, किन्तु मूलरूपेण प्रातिपदिकरूपेण यदि पश्यामः चेत् तु द्वि त्रि चतुः अग्रे पञ्चतः तु समानमेव अस्ति। अत्र पश्यन्तु, यदि सामान्य रूपेण पश्यामः चेत् कॉमन वर्ड तर्हि एकं न, अत्र एक द्वि द्वे इत्यस्य अत्र द्वि मूलरूपेण द्वि भवति, तस्य त्रिषु लिङ्गेषु द्वौ द्वे द्वे, तत्र त्रि भवति, त्रयः तिस्रः त्रीणि, तदनन्तरं चतुः भवति, चत्वारः पुल्लिङ्गे, स्त्रीलिङ्गे चतस्रः, चत्वारि नपुंसकलिङ्गे। अग्रे तु समस्या नास्ति, केवलम् अस्ति एतस्मिन्नेव, यत् एतस्य मूलं यदस्ति एक द्वि त्रि चतुः न, तु तथानुगुणं तत्र परिवर्तनम् अस्ति। ज्ञातवन्तः? द्वितीयं तत्र एवमपि अस्ति यत् तत्र वादनम् अथवा वादने परिवर्तनं भवति, तर्हि सर्वत्र तत् प्रातिपदिकं मूलं यद् भवति तद् यदि प्रयोगं कुर्मः, स्थापयामः, तदा समस्या न भवति, किन्तु भिन्नं किमपि भवति तदा तस्य विभक्तौ अपि परिवर्तनं करणीयं भवति। यथा एकं वनम् अस्ति अथवा एवं प्रकारेण लिखितवान्, किन्तु यदि वने भवति तदा एकस्मिन् वने एकः राजा आसीत् एवं प्रकारेण, तर्हि तथानुगुणं बारं बारं परिवर्तनं न भवेत् अग्रेपि। एतदर्थम् एक द्वि त्रि चतुः एतेषां प्रयोगः अभवत्। मन्ये अवगतवान् भवान्? थोड़ा स्पष्ट नहीं हो रहा है, ठीक है, चलिए आगे बढ़ते हैं। स्पष्ट नहीं हो रहा है इसमें। अब अस्पष्ट यद् अहम् उक्तवान् तदेव अस्ति, एतदस्ति व्याकरणस्य विषयः सर्वं नाम वही इसी कारण समझ में नहीं आ रहा है ना, व्याकरण का विषय हो गया इसलिए। शनैः शनैः अवगमिष्यति, किंचित तथापि अग्रे तु तथा समस्या भवति। आरम्भे किंचित समस्या भवति, किन्तु अग्रे सर्वमपि सम्यक् भविष्यति, चिन्ता मास्तु। एक निमेष। अत्र दृश्यते सम्यक्? जी जी जी। लोट् लकारस्य वयं तत्र रूपाणि पश्यामः। लोट् लकार तर्हि यथा अत्र धातुः अस्ति भाष, भाष धातुः अस्ति। भवान् भाषतां, कोऽपि अस्य अर्थपूर्वकं वक्तुं शक्नोति? भवान् भाषताम्, आप बोलें, या फिर आप बोलो। भवन्तौ भाषेताम्, आप दोनों बोलिए। भवन्तः भाषन्ताम्, आप सब बोलें, आप सभी बोलिए। त्वं भाषस्व, तुम बोलो। युवां भाषेथाम्, तुम दोनों बोलो। यूयं भाषध्वम्, तुम सब बोलो। अहम भाषे, अहम भाषे, मैं बोलूं। आवां भाषा वहै, हम दोनों बोलें। वयं भाषामहै, हम सभी बोलें। अत्र किमस्ति? लोट् लकारे अनुनयार्थे अपि भवति, कस्यापि अनुनयः विनयः करणीयः भवति। तदनन्तरं द्वितीयम् आदेशः। आदेशः कदा भविष्यति? यदा भवान् ज्येष्ठः अथवा भवती ज्येष्ठा, तदा आदेशः। यदि कनिष्ठः अथवा कनिष्ठा
कनिष्ठा अस्ति चेत् तत्र आदेशः न भवति। एतस्मात् तत्र नाम तत्र अनुरोधः करणीयः भवति न, अतः आदेशः अपि लोट् लकारे आदेशः अथवा अनुरोधः इति भवति। तर्हि कोऽपि पठितुम् इच्छति? अमित महोदय। लोट लकार प्रथम पुरुष एक वचन भवान भाषताम, द्विवचन भवन्तो भाषेताम, बहुवचन भवन्तः भाषन्ताम, मध्यम पुरुषः एकवचनं त्वं भाषस्व, मध्यम पुरुषः द्विवचनं युवां भाषेथां, मध्यम पुरुषः बहुवचनं यूयं भाषध्वम्, उत्तम पुरुषः एकवचनं अहं भाषे, उत्तम पुरुषः द्विवचनं आवां भाषावहे, उत्तम पुरुषः बहुवचनं वयं भाषामहे। शोभन। अग्रे अस्ति राजधातुः। राजधातुः राजधातुः इत्यस्य अग्रे अस्ति राजधातुः इत्यस्य वदिष्यति नाम रंजना महोदय। आम् महोदय। भवान् राजताम्, भवन्तौ राजताम्, भवन्तः राजन्ताम्, त्वं राजस्व, युवां राजेथाम्, यूयं राजध्वम्, अहं राजै, आवां राजावहे, वयं राजामहे। तर्हि राजधातोः अर्थं कोऽपि जानाति वा? राजधातुः भवति राज्यदीप्तौ। कोऽपि किमपि प्रष्टुमिच्छति वा? महोदय एकः प्रश्नः। कः प्रश्नः? एकः प्रश्नः अस्ति महोदय। महोदय लोट लकार जो है वो अग्नार्थ के संदर्भ में प्रयुक्त होता है ना? मेरी समझ ऐसी है, मैं सही हूँ या गलत हूँ ये मालूम नहीं महोदय, लेकिन लोट लकार जो है वो आग्नार्थ के रूप में, जैसे कि ऐसा कर दो, ये कर दीजिए, या फिर जैसे आपने कहा बड़ों के मैं बोलूं, आज्ञा अथवा अनुनय स्वयं से अब मैं अपने को क्या आज्ञा तो देंगे ना। मैं बोलूं क्या, मैं पढ़ूं ना, तो अनुनय अथवा आज्ञा भी लेनी है। तो मैं कहूं अहम वदानी एवं प्रकारेण भवान भाषताम, आप बोलें, हाँ, या फिर आप बोलिए। आज्ञा थोड़ा आदरार्थे बहुवचन, तो बोलिए, आप बोलिए, तो ये अनुनय अथवा आदेश। यदि त्वम कह दिए तो वहां पर तब ये मूल रूपेण बोधः भवति यत् कनिष्ठः अस्ति, यतः त्वम भाषस्व, तुम बोलो न। तर्हि राजधातुः राजदीप्तौ। लोट लकार इदानीं विद्य धातुः रूपाणि आगच्छन्ति। विद्य धातोः अत्र वदिष्यति दीप। लोट लकार विद्य धातु प्रथम पुरुष एकवचनं भवान् विद्यताम्, प्रथम पुरुष द्विवचनं भवन्तौ विद्यताम्, बहुवचनं भवन्तः विद्यन्ताम्, मध्यम पुरुष त्वं विद्यस्व, द्विवचनं युवां विद्येथाम्,
बहुवचनं यूयं विद्यध्वम्। उत्तम पुरुष अहं विद्ये। द्विवचनम् आवां विद्यावहै। बहुवचनं वयं विद्यामहै। शोभनम्। अत्र विद्य धातुः अस्ति यत् विद्यमाने भवान् विद्यताम् आप रहें। हाँ जी वदतु। ये राज धातु और विद्या धातु, इसका अर्थ बता सकें? विद्य धातु इत्युक्ते विद्यमाने न, विद्यमान सत्तायाम्। अत्र मूलरूपेण अत्र धातुः अस्ति विद् सत्तायाम्। यस्य सत्ता भवति, यस्य विद्यमानता न, भवान् विद्यताम् आप रहें, कहते नहीं आप रुकिए। अच्छा। आप विद्यमान रहिए, तथानुगुणम् अत्र विद्यताम् विद् धातुः अस्ति। राज धातुः अत्र अस्ति दीप्तौ। दीप्ति इत्युक्ते प्रकाशरूपेण, यथा भवान् राजताम्, आप प्रकाशित हों। भवन्तौ राजेताम्, आप दोनों प्रकाशित हों। एवं प्रकारेण भवन्तः राजन्ताम्, आप सभी प्रकाशित हों। ठीक, धन्यवाद। अग्रे अस्ति रमु धातुः। इत्यस्य कः वदिष्यति? रमु धातोः इदानीं पूजा महोदय। हाँ महोदय। लोट लकार रम धातु। भवान रम्यता, भवन्तौ रमेतां, भवन्तः रमन्तां, त्वं पुनः आरम्भं करोतु भवती। रम धातु एक वचन प्रथम पुरुष भवान रमतां, द्विवचनं भवन्तौ रमेतां, बहुवचनं भवन्तः रमन्तां, मध्यम पुरुष एक वचनं त्वं रमस्व, द्विवचनं मध्यम पुरुष युवां रमेथां, बहुवचनं यूयं रमध्वम्, उत्तम पुरुष एक वचनं अहं रमै, द्विवचनं आवां रमावहि, बहुवचनं वयं रमामहे। अत्र रमु धातुः इति क्रीडायां भवति। क्रीडायाम् इत्युक्ते नाम रमण करना अथवा क्रीडा करना, खेलना न। भवान रमताम, आप खेलिए। भवन्तौ रमेताम, आप दोनों खेलिए। भवन्तः रमन्ताम, आप सभी खेलिए या खेलें। तथैव त्वं रमस्व, तुम रमो या तुम खेलो, तुम रमण करो। एवं प्रकारेण अत्र अर्थः भविष्यति। अग्रे अस्ति अत्र म्री धातुः। अत्र म्री धातोः मृंग प्राण त्यागे भवति, मारना या फिर देह त्याग करना। तर्हि वृद्धः म्रियतां, वृद्ध मरे न, या मर जाए। एवं प्रकारेण अर्थः भविष्यति। अत्र अस्य अत्र अग्रे वदिष्यति नीरज। नीरज महोदय। लोट लकारः म्रि धातु प्रथम पुरुष एक वचन वृद्धः म्रियताम्, वृद्धो म्रियताम्, वृद्धः म्रियन्ताम्, मध्यम पुरुष म्रियन्ताम्। जी सर। त्वं म्रियस, म्रियस्व, म्रियस्व, त्वं म्रियस्व, युवां म्रियतां, यूयं म्रियध्वम्, उत्तम पुरुष अहं म्रिये, आवां म्रियावहे, वयं म्रियामहे। जी सर।
अत्र अग्रे अस्ति कम। महोदय महोदय महोदय, हम लोग संस्कृत पढ़ने वाले संस्कारित भाषा वाले हैं जी, संस्कारित भाषा है जी। तो एक मिनट वो नीचे कीजिए ना, उसको थोड़ा ऊपर कीजिए। वृद्धा म्रियताम ऐसा क्यों कहें, वृद्ध को मर जाए ऐसा क्यों कहें, उसके जगह हम दुष्ट दुर्जन ऐसा जोड़ दें, ज्यादा अच्छा रहेगा। हम क्यों इस तरह की बात करें? ये देखिए, ये वाक्य है। नहीं, वाक्य फिर भी से वहां पर ऐसे शब्द रखिए जिसको बोले तो अच्छा लगे, बोलने पर भी अच्छा लगना चाहिए ना जी। वृद्धा अमृयताम ऐसा कह रहे हैं तो अच्छा लग रहा है क्या? नहीं लग रहा है। वहां पर दुष्ट कर दीजिए ना, दुष्टः दुष्टौ दुष्टाः ऐसा कर दीजिए। अस्तु भवतः किंतु अत्र कल्पना कर सकते हैं, रावण कंस कर दीजिए वहां पर जो भी है, असुर कर दीजिए, दानव कर दीजिए, जो भी करना है, लेकिन वृद्ध कह रहे हैं तो थोड़ा सा ठीक नहीं लग रहा मुझे। सर आप सही कह रहे हैं। नहीं सर, अटपटा लग रहा है, बोलने में ही अटपटा लग रहा है सर, आप सही कह रहे हैं। अस्तु भवतु, परिवर्तनं भविष्यति, चिन्ता मास्तु। अग्रे नाम यत् PDF मध्ये यत् निर्माणं जातमस्ति तदेव पूर्वमस्ति। PPT मध्ये अहं परिवर्तनं करिष्यामि, चिन्ता मास्तु। अग्रे अस्ति लोट् लकारः कम्प धातुः। कम्प धातुः अत्र वदिष्यति ज्योत्स्ना महोदय। हाँ महोदय, लोट् लकारः कम्प धातु, प्रथमपुरुषः एकवचन, भवान् काम्यतां, भवन्तौ काम्यतां, भवन्तः काम्यन्तां, त्वं कामस्व, युवां कामयेतां, यूयं कामयध्वम्, अहं काम्यै, आवां कामयावहै, वयं कामयामहे। वयं कामयामहे। शोभनम्। वृद धातुः अत्र अग्रे वदिष्यति रंजना महोदय। महोदय, भवान् वर्धताम्, भवन्तौ वर्धेताम्, भवन्तः वर्धन्ताम्, त्वं वर्धस्व, युवां वर्धेताम्, यूयं वर्धध्वम्, अहं वर्धै, आवां वर्धावहै, वयं वर्धामहे। अस्तु। अग्रे अस्ति लोट् लकार शुभ धातुः। वदिष्यति नाम एक निमेष कटपत् इतः एव दृष्ट्वा वदामि तावत्। अर्चना महोदय। भवान् शोभताम्, भवन्तौ शोभेताम्, भवन्तः शोभन्ताम्, त्वं शोभस्व, युवां शोभेताम्, यूयं शोभध्वम्, अहं शोभै, आवां शोभावहै, वयं शोभामहै। ऊह धातु। ऊह धातोः वदिष्यति
एक निमेष। ब्रह्मपाल महोदय, गुरु जी इसका भी अर्थ बता दीजिए। कस्य? ऊह। ऊह इत्युक्ते तर्क करना ना, तर्क करना या फिर कल्पना करना। भवान ऊहताम, भवान ऊहताम, हम्म, भवन्तौ ऊहेताम, भवन्तः ऊहन्ताम, आम, त्वम् ऊहस्व, हम्म, युवाम् ऊहेथाम, हम्म, विद्यम् ऊहध्वम्, हम्म, अहम् ऊहै, आवाम् ऊहावहे, वयम् ऊहामहे। वयम् ऊहामहै। आम, शोभनम्। अग्रे पश्यामः वयम् अजन्त स्त्रीलिङ्गाः कथं, यथा अच अन्त। इदानीं सर्वेपि म्यूट् कुर्वन्तु। अच येषाम् अन्ते अस्ति तादृशाः शब्दाः अजन्त भवन्ति। ब्रह्मत्यागी महोदय म्यूट् भवतु। अत्र अच अन्त स्त्रीलिंगाः इत्युक्ते अच येषाम् अन्ते अस्ति। अच इत्युक्ते स्वराः, स्वर जिसके अंत में है ऐसे स्त्रीलिंगाः, स्त्रीलिंग शब्द। यथा बालिका इति पश्यामः च, ब आ ल ई क आ, आकारान्तः इत्युक्ते बालिका, माला, गीता, सीता, मीता, अर्चना, तत्र पश्यामः चेत् सुरेखा, पूजा इत्यादयः, ज्योत्स्ना, रंजना आकारान्त स्त्रीलिंग शब्दाः सन्ति। इदानीं कस्यापि ध्वनिः आगच्छति। ब्रह्मपाल महोदय म्यूट् भवतु, भवता ध्वनिः सम्यक् न आगच्छति। तदनन्तरं भवति ईकारान्तः। यथा अस्ति नदी, पश्यन्तु, न अ द तदनन्तरम् ई, दीर्घैकारान्तः। यथा नदी, पार्वती, इतोपि घटी, सूची, मालती, पार्वती, सरस्वती इत्यादयः। अत्र तदनन्तरम् इकारान्तशब्दाः यथा म अ त इ, मतिः न, तर्हि इकारान्तः शब्दः अस्ति। मतिः, बुद्धिः इत्यादयः। यथा कटिः, एतदपि इकारान्तः, अयमपि इकारान्तः शब्दः। तदनन्तरम् अस्ति मातृ इत्युक्ते ऋकारान्तः, म अ त रि, मातृ, दुहित्री, स्वश्री इत्यादयः ऋकारान्त शब्दाः सन्ति। यथा अत्र पश्यामः चेत् बालिका, सीता, श्यामा आकारान्त स्त्रीलिंग शब्दाः, धेनुः, तनु उकारान्त स्त्रीलिंग शब्दाः, देवी, लेखनी, वेल्लनी ईकारान्त स्त्रीलिंग शब्दाः, मातृ, दुहित्री इत्यादयः ऋकारान्त स्त्रीलिंग शब्दाः सन्ति। अब एतेषां त्रिषु वचनेषु कथं प्रयोगः भवति इति वयं पश्यामः। अजन्ते स्त्रीलिंग शब्दानां प्रथमा विभक्तौ त्रिषु वचनेषु वाक्यप्रयोगः। यथा एकवचने वाक्यप्रयोगः कथं भवति, कस्य, अजन्ति स्त्रीलिंग शब्दानां की, बालिका गच्छति, सीता लिखति, श्यामा पठति, धेनुः दुग्धं ददाति, तनुः कृशा अस्ति, देवी आशीर्वादं ददाति, एषा मोहनस्य लेखनी अस्ति, वेल्लनी पाकशालायाम् अस्ति, माता चायं ददाति, दुहिता विद्यालयं गच्छति। इत्युक्ते आकारान्त, ईकारान्त, उकारान्त, ऋकारान्त सर्वेषामपि शब्दानां प्रथमा विभक्तौ
मूलरूपेण अत्र एकवचने वाक्यप्रयोगः अस्ति। इतोपि द्विवचने बहुवचने च श्वः वदिष्यामि, तावत् भवन्तः अभ्यासं कृत्वा आगच्छन्तु। वयं शान्तिमन्त्रं वदामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः। हाँ, तर्हि श्वः समयेन भवन्तः आगच्छन्तु। अन्यस्य कस्यापि यदि भिन्नप्रश्नः भवति चेत् अन्ते प्रष्टुं शक्नुवन्ति। महोदय रोज होगी कक्षा? हाँ, इयं कक्षा प्रतिदिनं भवति।